ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच। निमिरिक्ष्वाकुतनयो वसिष्ठमवृतर्त्विजम् आरभ्य सत्रं सोऽप्याह शक्रेण प्राग्वृतोऽस्मि भोः। तन्निर्वर्त्यागमिष्यामि तावन्मां प्रतिपालय। तूष्णीमासीद्गृहपतिः सोपेन्द्रस्याकरोन्मखम्। निमिश्चलमिदं विद्वान् सत्रमारभतात्मवान्। ऋत्विग्भिरपरैस्तावन्नागमद्यावता गुरुः। शिष्यव्यतिक्रमं वीक्ष्य निर्वर्त्य गुरुरागतः। अशपत्पतताद्देहो निमेः पण्डितमानिनः। निमिः प्रतिददौ शापं गुरवे धर्मवर्तिने। तवापि पतताद्देहो लोभाद्धर्ममजानतः। इत्युत्ससर्जस्वन्देहं निमिरध्यात्मकोविदः। मित्रावरुणयोर्जज्ञे उर्वश्यां प्रपितामहः। गन्धवस्तुषु तद्देहं निधाय मुनिसत्तमाः। समाप्ते सत्रयागेथ देवानोचुः समागतान्। राज्ञो जीवतु देहोऽयं प्रसन्नाः प्रभवो यदि। तथेत्युक्ते निमिः प्राह मा भून्मे देहबन्धनम्। यस्य योगं न वाञ्छन्ति वियोगभयकातराः। भजन्ति चरणाम्भोजं मुनयो हरिमेधसः। देहं नावरुरुत्सेहं दुःखशोकभयावहम्। सर्वत्रास्य यतो मृत्युर्मत्स्यानामुदके यथा। देवा ऊचुः। विदेह उष्यतां कामं लोचनेषु शरीरिणाम्। उन्मेषणनिमेषाभ्यां लक्षितोऽध्यात्मसंस्थितः। अराजकभयं नृणां मन्यमानामहर्षयः। देहं ममन्थुस्म निमेः कुमारः समजायत। जन्मना जनकः सोऽभूद्वैदेहस्तु विदेहजः। मिथिलो मथनाज्जातो मिथिलायेन निर्मिता। तस्मादुदावसुस्तस्य पुत्रो भून्नन्दिवर्धनः। ततः सुकेतुस्तस्यापि देवरातो महीपते। तस्माद्बृहद्रथस्तस्य महावीर्यः सुधृत्पिता। सुधृतेर्धृष्टकेतुर्वै हर्यश्वोऽथ मरुस्ततः। मरोः प्रतीपकस्तस्माज्जातः कृतिरथो यतः। देवमीढस्तस्य सुतो विश्रुतोऽथ महाधृतिः। कृतिरातस्ततस्तस्मान्महारोमाथ तत्सुतः। स्वर्णरोमासुतस्तस्य ह्रस्वरोमा व्यजायत। ततः सीरध्वजो जज्ञे यज्ञार्थं कर्षतो मही। सीता सीराग्रतो जाता तस्मात् सीरध्वजस्मृतः। कुशध्वजस्तस्य पुत्रस्ततो धर्मध्वजो नृपः। धर्मध्वजस्य द्वौ पुत्रौ कृतध्वजमितध्वजौ। कृतध्वजात् केशिध्वजः खाण्डिक्यस्तु मितध्वजात्। कृतध्वजसुतो राजन्नात्मविद्याविशारदः। खाण्डिक्यः कर्मतत्त्वज्ञो भीतः केशिध्वजाद्रुतः। भानुमांस्तस्य पुत्रो भूच्छतद्युम्नस्तु तत्सुतः। शुचिस्तत्तनयस्तस्मात् सनद्वाजस्ततोऽभवत्। ऊर्ध्वकेतुः सनद्वाजादजोध पुरुजित्सुतः। अरिष्टनेमिस्तस्यापि श्रुतायुस्तत्सुपार्श्वकः। ततश्चित्ररथो यस्य क्षेमधिर्मिथिलाधिपः। तस्मात् समरथस्तस्य सुतः सत्यरथस्ततः। आसीदुपगुरुस्तस्मादुपगुप्तोऽग्निसम्भवः। वस्वनन्तोऽथ तत्पुत्रो युयुधो यत्सुभाषणः। श्रुतस्ततो जयस्तस्माद्विजयोऽस्मादृतः सुतः। शुनकस्तत्सुतो जज्ञे वीतहव्यो धृतिस्ततः। बहुलाश्वो धृतेस्तस्य कृतिरस्य महावशी। एते वै मैथिला राजन्नात्मविद्याविशारदाः। योगेश्वरप्रसादेन द्वन्द्वैर्मुक्ता गृहेष्वपि। इति श्रीमद्भागवते महापुराणे। पारमहंस्यां संहितायां नवमस्कन्धे निमिवंशानुवर्णनन्नाम त्रयोदशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।